आत्मज्ञानं धनुषधर्मेन्द्रः पुरा मिथिलेश्वरस्य जनकस्य राजपुरोहितः कदाचित् वेदान्तव्याख्यानावसरे अवदत् कश्चन पुरुषः अश्वारोहणाय यावत् स्वपादम् उदस्थापयत् तावता एव तेन समाधिस्थितिः प्राप्ता। अस्य अर्थः यद् आत्मज्ञानं झटिति अपि प्राप्यते इति। एतद् आकर्ण्य राज्ञः जनकस्य मनसि संशयः समुद्भूतः। सः झटिति पण्डितं विरमय्य अवदत्, एतत् असम्भवं, समाधिस्थितिः तथा अल्पे काले प्राप्तुं न शक्या। यदि तथा शक्यते इति भवान् मन्यते तर्हि तत् वाक्यं प्रमाणयित्वा एव अग्रे व्याख्यानम् अनुवर्तयतु इति। किन्तु तत् प्रमाणीकर्तुं सः विद्वान् शक्तः न अभवत्। अतः सः अवदत्, मम असामर्थ्ये सत्यपि शास्त्रवाक्यम् असत्यं तु भवितुं न अर्हति एव, यतः शास्त्रग्रन्थाः ऋषिभिः विद्वद्भिः च विरचिताः इति। एतत् उत्तरं श्रुत्वा राजा कुपितः अभवत्। सः तं पण्डितं कारागृहे अस्थापयत् एवं यः यः विद्वान् राज्ञः संशयं निवारयितुं समर्थः न अभवत् सः सर्वः अपि कारागृहे स्थापितः अभवत्। एतस्मात् भीताः बहवः पण्डिताः राष्ट्रात् एव निर्गताः। तथा गच्छन्तः केचन मार्गे महर्षिम् अष्टावक्रं दृष्ट्वा सर्वं विवृतवन्तः। तदा अष्टावक्रः अवदत्, अहं शास्त्रवाक्यं सत्यत्वेन निरूपयिष्यामि। भवन्तः मम सन्देशं राज्ञः सम्मुखे उपस्थापयन्तु इति। ततः ते पण्डिताः राजनम् अष्टावक्रस्य सन्देशं श्रावितवन्तः। स्वस्य प्रश्नस्य उत्तरं प्राप्यते इति आनन्दितः राजा महर्षिम् आनेतुं सेविकां प्रेषितवान्। अष्टावक्रः उपस्थितः राजा अभिवादनेन तं स्वागतीकृतवान्। महर्षिः सर्वान् अनपराधान् पण्डितान् आदौ मोचय इति आदिष्टवान्। राजा गुरोः आदेशम् अनुसृत्य पण्डितान् कारागृहात् मोचितवान्। तदनन्तरं राजा अष्टावक्रम् अवदत्, भगवान् शास्त्रवाक्यं सत्यत्वेन निरूप्यताम् इति। महर्षिः अवदत्, वत्स, अहम् एकान्ते भवतः संशयं निवारयिष्यामि, न तु अत्र इति। ततः जनकः अष्टावक्रः च नगरात् बहिः स्थितं किञ्चन निर्जनं स्थानं प्राप्तवन्तौ। जनकः गुरवे आसनं दत्त्वा स्वयं क्षितौ गुरौ समीपे अतिष्ठत्। अष्टावक्रः अवदत्, ज्ञानोपदेशात् पूर्वं शिष्येण गुरुः साष्टाङ्गं नमस्कर्तव्यः इति। जनकः अष्टावक्रं साष्टाङ्गं नमस्कृतवान्। ततः उत्थानाय प्रयतमानः सः एकं पादं यावत् उन्नीतवान्। तावता एवमेव स्थितिः भवतु ते इति उक्त्वा अष्टावक्रः ततः अदृश्यतां गतः। तस्मात् क्षणात् जनकः तत्रैव उन्नीतपादस्थितौ प्रज्ञाहीनः स्तब्धः च समूर्तिः इव अतिष्ठत्। एवमेव बहूनि दिनानि अतीतानि। राजा पुनः नगरं न प्रत्यागतः एव। तस्मात् अमात्यादयः सर्वे चिन्तातुराः अभवन्। ते राजानं सर्वत्र अन्विष्टवन्तः। अन्ते तैः निर्जने स्थाने राजा प्रज्ञाहीनतया उन्नीतपादस्थितौ प्राप्तः। तैः तस्यां स्थितौ एव राजानगरं प्रति आनीतः। अष्टावक्रस्य कारणतः एव एवं जातम् इति जानन्तः अमात्यादयः सर्वत्र अष्टावक्रस्य अन्वेषणं कृतवन्तः। प्रयत्नेन अष्टावक्रं प्राप्य ते प्रार्थनां कृतवन्तः, राज्ञः एषा स्थितिः कृपया निवारणीया इति। तेषां निवेदनं स्वीकृत्य अष्टावक्रः राजानं
पूर्वतनीं स्थितिं प्रापयत् स्वतपःशक्त्या। ततः राजानम् अपृच्छत्, भवतः अनुभवः कथम् आसीत् इति। राजा अवदत्, इदानीं मम मनसः सन्तोषः महान् इति। तदा अष्टावक्रः, त्वम् अधुना आत्मज्ञानं प्राप्तुं योग्यः असि इति उक्त्वा तस्मात् दिनात् बहुकालं यावत् तम् आत्मज्ञानम् उपदिष्टवान्। तदनन्तरं राजा गुरुम् अष्टावक्रं सभायां सम्पूज्य अवदत्, भगवन्, भवतः अनुग्रहेण मम संशयाः विनष्टाः। मम अज्ञानस्य कारणेन शास्त्रवाक्ये मया संशयः कृतः, परम् अद्य भवतः कृपया मया ज्ञातं शास्त्रविषयाः सर्वदा सत्याः इति मम अपराधः क्षन्तव्यः इति। तदा अष्टावक्रः अवदत्, वत्स, गुरः कृपा यदि स्यात् तर्हि अविलम्बेन आत्मज्ञानं प्राप्तुं शक्यम् इति। शास्त्रवाक्यं यत् वदति तत्तु असत्यं भवितुं न अर्हति एव इत्येतत् सर्वदा स्मर इति।